నమామీశ్వరం సచ్చిదానందరూపం లసత్కుండలం గోకులే వ్రజమానం యశోధాభియోలోకలాదావమానం పరామృష్టమంత్యంతో తోధృత్య గోప్యా रुदं तं मुहुर्नेत्रयुग्मं रुजं तं कराम्बोजयुग्मेन सातङ्कनेत्रं मुहुश्वासकम्पत्रिरेखाङ्ककण्ठ स्थितग्रैव दामोदरं भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषं निमज्जन्त माख्यापयन्तं तदीयेषिताग्नेषु भक्तैर्जितत्वं पुनः प्रेमतस्तं शतावृत्ति वन्दे वरं देवमोक्षं न मोक्षावधिं वा न चान्यं वृणेऽहं वरेशादपि इदं तेव पूर्णाद गोपालबालं सदा मे मनस्या विरास्तां किमन्यै इदं ते मुकाम्भोजमत्यन्तनीलैर्वृतं कुन्तलैः स्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्तधरं मे मनस्या विरास्तं मलं लक्षलाभैः नमो देवदामोदरानन्तविष्णो प्रसीद प्रभो दुःखजलाब्धिमग्नं कृपादृष्टिवृष्ट्यातिदीनं बताणु गृहाणेश मामग्नमेद्यक्षिदृश्य कुबेरात्मजौ भक्तमोत्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तदा प्रेमभक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्तेऽस्तु दाम्ने स्फुरद्दीप्तिदाम्ने त्वदीयोदरायाद विश्वस्वधाम्ने नमो राधिकायै त्वदीयप्रियायै नमो नन्तलीलाय देवाय तुभ्यं नमो नन्तलीलाय देवाय तुभ्यं नमो नन्तलीलाय देवाय तुभ्यम् इति श्रीमद्पद्मपुराणे श्रीदामोदराष्टकं सम्पूर्णम् सर्वं श्रीकृष्णार्पणमस्तु।